द्वादशः सर्गः। कैकेयी निवर्तनप्रयासः। ततः श्रुत्वा महाराजः कैकेय्या दारुणं वचः चिन्तामभिसमापेदे मुहूर्तं प्रतताप च किन्नु मे यदि वा स्वप्नश्चित्तमोहोऽपि वा मम अनुभूतोपसर्गो वा मनसो वाप्युपद्रवः इति सञ्चिन्त्य तद्राजा नाध्यगच्छत्तदा सुखं प्रतिलभ्य ततः संज्ञां कैकेयी वाक्यताडितः व्यथितो विक्लवश्चैव व्याघ्रीन् दृष्ट्वा यथा मृगः असंहृतायामासीनो जगत्यां दीर्घमुच्छ्वसन् मण्डले पन्नगोरुद्धो मन्त्रैरिव महाविषः अहोधिगिति सामर्शो वाचमुक्त्वा नराधिपः मोहमापे दिवान् भूयः शोकोपहतचेतनः चिरेण तु नृपः संज्ञां प्रतिलभ्य सुदुःखितः कैकेयीमब्रवीत् क्रुद्धः प्रदहन्निव चक्षुषा नृशंसे दुष्टचारित्रे कुलस्यास्य विनाशिनी किं कृतं तव रामेण पापे पापं मयापि वा सदा ते जननी तुल्यां मृत्युं महति राघवः तस्यैव त्वमनर्थाय किन्निमित्तमिहोद्यता त्वं मयात्मविनाशाय भवनं स्वं निवेशिता अविज्ञानान् नृपसुता व्याली तीक्ष्णविषा यथा जीवलोके यदा सर्वो रामस्याः गुणस्वतम् अपराधं कमुद्दिश्य त्यक्ष्यामीटमहं सुतं कौसल्यां वा सुमित्रां वा त्यजेयमपि वा श्रियं जीवितं वात्मनो रामन्नत्वेव पितृवत्सलं परा भवति मे प्रीतिर्दृष्ट्वा तनयमग्रजम् आपश्यतस्तु मे रामन्नष्टा भवति चेतना तिष्ठेल्लोको हि विना सूर्यं सस्यं मा सलिलं विना न तु रामं विना देहे तिष्ठेत्तु मम जीवितम् तदलं त्यज्यतामेष निश्चयः पापनिश्चये अपि ते चरणो मूर्ध्ना स्पृशाम्येष प्रसीद मे किमिदं चिन्तितं पापे त्वया परमदारुणम् अथ जिज्ञाससे मां त्वं भरतस्य प्रिया प्रिये अस्तु यत्त्वया पूर्वं व्याहृतं राघवं प्रति समे ज्येष्ठसुतः श्रीमान् धर्मज्येष्ठ इतीव मे तत्त्वया प्रियवादिन्या सेवार्थं कथितं भवेत् तच्छ्रुत्वा शोकसन्तप्ता सन्तापयसि मां भृशम् आविष्टासि गृहे शून्ये सा त्वं परवशं गता इक्ष्वाकूणाङ्कुले देवि सम्प्राप्तस्सु महानयम् अनयो नयसम्पन्ने यत्र ते विकृता मतिः न हि किञ्चिदयुक्तं वा विप्रियं वा पुरा मम अकरोस्त्वं विशालाक्षितेन न श्रद्धयाम्यहं ननु ते राघवस्तुल्यो भरतेन महात्मना बहुशो हि सुबाले त्वं कथा कथयसे मम तस्य धर्मात्मनो देवि वने वासं यशस्विनः कथं रोचयसेभिर्नववर्षाणि पञ्च च अत्यन्तसुकुमारस्य तस्य धर्मे घृतात्मनः कथं रोचयसे वासमरण्ये भृशदारुणे रोचयस्यभिरामस्य रामस्य शुभलोचने तव शुश्रूषमाणस्य किमर्थं विप्रवासनं रामोऽपि भरताद्भूयस्तव शुश्रूषते सदा विशेषं त्वयि तस्मात् तु भरतस्य न लक्षये शुश्रूषां गौरवञ्चैव प्रमाणं वचनक्रियां कस्ते भूयस्तरां कुर्यादन्यत्र मनुजर्षभात् बहूनां स्त्रीसहस्राणां बहूनां चोपजीविनां परिवादोपवादो वा राघवेनोपपद्यते सान्त्वयन् सर्वभूतानि रामः शुद्धेन चेतसा गृह्णाति मनुजव्याघ्रः प्रियैर्विषयवासिनः सत्येन लोकान् जयति दीनान् दानेन राघवः गुरून् शुश्रूषया वीरो धनुषा युधि छत्रवान् सत्यं दानं तपस्त्यागो मित्रता शौचमार्जवं विद्या च गुरुशुश्रूषा ध्रुवाण्येतानि राघवे तस्मिन्नार्जवसम्पन्ने देवि देवोपमे कथं पापमाशंससे रामे महर्षिसमतेजसि न स्मराम्यप्रियं वाक्यं लोकस्य प्रियवादिनः स कथं त्वत्कृते रामं वक्ष्यामि प्रियमप्रियं क्षमा यस्मिन् तपस्त्यागः सत्वं धर्मः कृतज्ञता अविहिंसा च भूतानां तमृते वा गतिर्मम मा वृद्धस्य कैकेयी गतान्तस्य तपस्विनः दीनं लालप्यमानस्य कारुण्यं कर्तुमर्हसि पृथिव्यां साकरान्तायां यत्किञ्चिदधिगम्यते तत्सर्वं तव दास्यामि मा च त्वां मन्युराविशेत् अञ्जलिं कुर्मि कैकेयी पादौ चापि स्पृशामि ते शरणं भव रामस्य मा धर्मो मामिह स्पृशेत् इति दुःखाभिसन्तप्तं विलपन्तमचेतनं घूर्णमानं महाराजं शोकेन समभिप्लुतं पारं शोकार्णवश्यासो प्रार्थयन्तं पुनः पुनः
प्रत्युवाचाथ कैकेयी रौद्रा रौद्रतरं वचः यदि दत्त्वा वरौ राजन् पुनः प्रत्यनुतप्यसे धर्मिकत्वं कथं वीरपृथिव्यां कथयिष्यसि यथा रमेता बहवस्त्वया राजर्षयः सह कथयिष्यन्ति धर्मज्ञा तत्र किं प्रतिवक्षसि यस्याः प्रसादे जीवामि या च मामभ्यपालयत् तस्याः कृतं मया मिथ्या कैकेय्या इति वक्षसे किल्बिषं त्वं नरेन्द्राणां करिष्यसि नराधिपा यो दत्त्वा वरमद्यैव पुनरन्यानि भाषसे शैभ्यश्येन कपोति ये स्वमांसं पक्षिणे ददौ अलर्कश्चक्षुषी दत्त्वा जगाम गतिमुत्तमां सागरः समयं कृत्वा न वेलामतिवर्तते समयं मानृतं काशीः पूर्ववृत्तमनुस्मरन् सत्त्वं धर्मं परित्यज्य रामं राज्याभिषिच्य च सह कौसल्यया नित्यं रन्तुमिच्छसि दुर्मते भवत्वधर्मो धर्मो वा सत्यं वा इति वानृतं यत्त्वया संश्रुतं मह्यं तस्य नास्ति व्यतिक्रमः अहं हि विषमद्यैव पीत्वा बहुतवाग्गतः पश्यतस्ते मरिष्यामि रामो यद्यभिषिच्यते एकाहमपि पश्येयं यद्यहं राममातरम् अञ्जलिं प्रतिगृह्णन्तीं श्रेयो ननुमतिर्मम भरतेनात्मनाशाहं शेपेते मनुजाधिप यथा नान्येन तुष्येयमृते रामविवासनात् एतावदुक्त्वा वचनं कैकेयी विररामः विलपन्तञ्च राजानन्न प्रतिव्याजहारसा श्रुत्वा च राजा कैकेय्या वाक्यं परमदारुणं रामस्य च वने वासमैश्वर्यं भरतस्य च नाभ्यभाषत कैकेयीं मुहूर्तं व्याकुलेन्द्रियः प्रक्षयिता निमिषो देवीं प्रियामप्रियवादिनीं तां हि वज्रसमां वाचामाकर्ण्यं हृदयच्छिदं दुःखशोकमयीं घोरां राजा न सुखितोऽभवत् सदेव्या व्यवसायञ्च घोरञ्च शपथं कृतं ध्यात्वा रामेति निःश्वस्य छिन्नस्तरुरिवापतत् नष्टचित्तो यथोन्मत्तो विपरीतो यथातुरः हृष्टतेजा यथा सर्पो बभूव जगतीपतिः दीनयातु गिरा राजा इति होवाच कैकेयीम् अनर्थमिममत्यर्थं केन त्वम् उपदर्शिता भूतोपहतचित्ते वा ब्रुवन्ति मान्न लज्जसे शीलव्यसनमेतत्ते नाभिजानाम्यहं पुरा बालायास्तत्विदानीं ते लक्षये विपरीतवत् कुतो वा ते भयं जातं या त्वमेवं विधं वरं राष्ट्रे भरतमासीनं वृणीषे राघवं वने वीरमयितेन भावेन त्वमेतेनानृतेन वा यदि भर्तुः प्रियं कार्यं लोकस्य भरतस्य च नृशंसे पापसङ्कल्पे क्षुद्रे दुष्कृतकारिणि किन्नु दुःखमलीकं वा मयि रामेण पश्यसि न कथञ्चिदृते रामाद् भरतो राज्यमावसेत् रामादपि हितं मन्ये धर्मतो बलवत्तरम् कथं द्रक्ष्यामि रामस्य वनं गच्छेति भाषिते मुखवर्णं विवर्णन्तं यथैवेन्दुमुपप्लुतं तां हि मे सुकृतां बुद्धिं सुहृद्भिः सह निश्चितं कथं द्रक्ष्याम्यपावृत्तां परैरिव हतां च मो किं मां वक्षन्ति राजानो नानादिग्भ्यः समागताः बालो बतायमैक्ष्वाकश्चिरं राज्यमकारयत् यदा तु बहवो वृद्धा गुणवन्तो बहुश्रुताः परिप्रक्ष्यन्ति काकुत्स्थं वक्ष्यामि किमहं तदा कैकेय्या क्लिश्यमानेन पुत्रः प्रव्राजितो मया यदि सत्यं ब्रवीम्येतदसत्यं भविष्यति किं मां वक्षति कौसल्या राघवे वनमास्तिते किञ्चैनां प्रतिवक्ष्यामि कृत्वा विप्रियमीदृशं यदा यदा च कौसल्या दासीवच्च सखीवच भार्यावद्भगिनीवच्च मातृवच्छोपतिष्ठति सततं प्रियकामा मे प्रियपुत्रा प्रियं वदा न मया सत्कृता देवी सत्कारार्हा कृते तव इदानीं तत्तपतिमां यन्मया सुकृतं त्वयि आपथ्यव्यञ्जनोपेतं भुक्तमन्नमिमातुरं विप्रकारञ्च रामस्य सम्प्रयाणं मनस्य च सुमित्रा प्रेक्षवैभीता कथं मे विश्वसिष्यति कृपणं वद वैदेही श्रोष्यति द्वयमप्रियं मां च पश्यत्वमापन्नं रामं च वनमाश्रितं वैदेही बत मे प्राणान् शोचन्ति क्षपयिष्यति हीना हिमवतः पार्श्वे किन्नरेणेव किन्नरी न हि राममहं दृष्ट्वा प्रवसन्तं महावने चिरञ्जीवितुमाशंसे रुदन्तीं चापि मैथिलीं सा नूनं विधवा राज्यं सपुत्रा करयिष्यसि सतीं त्वामहमत्यन्तं व्यवस्याम्य सतीं
रूपिणीं विषसंयुक्तां पीत्वेव मदिरान् नरः अनृतैर्बतमांसान् त्वयि सान्त्वयन्ति स्म भाषसे गीतशब्देन समृद्ध्या लुब्धो मृगमिवावधीः अनार्य इति मामार्यः पुत्रविक्रयिणं ध्रुवं धिक्करिष्यन्ति रथ्यासु सुरापं ब्राह्मणं यथा आहो दुःखमहो कृच्छ्रं यत्र वाचक्षमे तव दुःखमेवं विधं प्राप्तं पुरा कृतमिवाशुभम् चिरं खलु मया पापे त्वं पापेनाभिरक्षिता आज्ञानादुपसम्पन्ना रज्जुरुद्बन्धिनी यथा रममाणस्त्वया सार्धं मृत्युं त्वां नाभिलक्षये बालोर्हसि हस्तेन कृष्णसर्पमिवास्पृशं मया ह्यपितृकः पुत्रः स महात्मा दुरात्मना तन्तुमान् जीवलोकोऽयं नूनमाक्रोष्ठुमर्हति बालिशोपतकामात्मा राजा दशरथो भृशं स्त्रीकृते यः प्रियं पुत्रं मनं प्रस्थापयिष्यति व्रतैश्च ब्रह्मचर्यैश्च गुरुभिश्चोपकर्षितः भोगकाले महत्कृच्छ्रं पुनरेव प्रतिपत्स्यते नालं द्वितीयं वचनं पुत्रो मां प्रतिभाषितुं सवनं प्रव्रजेत्युक्तो बाढमित्येव वक्ष्यति यदि मे राघवः कुर्याद्वनं गच्छेति भाषितः प्रतिकूलं प्रियं मे स्यान्न तु वत्सः करिष्यति शुद्धभावो हि भावं मे न तु ज्ञास्यति राघवः राघवे हि वनं प्राप्ते सर्वलोकस्य धिक्कृतं मृत्युरक्षमणीयं मां नयिष्यति यमक्षयं मृते मयि गते रामे वनं मनुजपुङ्गवे इष्टे मम जने शेषे किं पापं प्रतिपतस्यसे कौसल्यामाञ्च रामञ्च पुत्रौ च यदि हास्यति दुःखान्यसहती देवी मामेवानुमर्ष्यति कौसल्याञ्च सुमित्राञ्च माञ्च पुत्रैस्त्रिभिः सह प्रक्षिप्य नरके सा त्वं कैकेयी सुखिता भव मया रामेण च त्यक्तं शाश्वतं सत्कृतं गुणैः इक्ष्वाकुकुलमक्षोभ्यामकुलं पालयिष्यसि प्रियं चेद्भरतस्यैतत् रामप्रव्राजनं भवेत् मा स्म मे भरतः कार्षीत् प्रेतकृत्यं गतायुषः हन्ता नार्ये ममामित्रे सकामा भव कैकेयी मृते मयि गते रामे वनं पुरुषपुङ्गवे सेदानीं विधवा राज्यं सपुत्रा कारयिष्यसि त्वं राजपुत्री वादेनान्यवसो मम वेश्मनि अकीर्तिश्चातुला लोके ध्रुवः परिभवश्च मे सर्वभूतेषु चावज्ञा यथा पापकृतस्तथा कथं रथैर्विभुर्यात्वा गजाश्वैश्च मुहुर्मुहुः पद्भ्यां रामो महारण्ये वत्सो मे चिरिष्यति यस्य त्वाहारसमये सूदाः कुण्डलधारिणः अहं पूर्वाः पचन्ति स्म प्रशस्तं पानभोजनं सकथन्नु कषायानि तिक्तानि कुटुकानि च भक्षयन् वन्यमाहारं सुतो मे वर्तयिष्यति महार्हवस्त्रसंवीतो भूत्वा चिरसुखोचितः काषायपरिधानस्तु कथं भूमौ निवच्छति कस्यैतद्दारुणं वाक्यमेवं विधमचिन्तितं रामस्यारण्यगमनं भरतस्याभिषेचनं धिगस्तु योषितो नाम शटाः स्वार्थपराः सदा न ब्रवीमि स्त्रियः सर्वा भरतस्यैव मातरम् अनर्थभावेत्थपरे न शंसे ममानुतापायनिविट्टभावे किमप्रियं पश्यसि मन्निमित्तं हितानुकारिण्यथवापि रामे परित्यजेयुः पितरो हि पुत्रान् भार्याः पतीन् चापि कृतानुरागाः कृत्स्नं हि सर्वं कुपितं जगत् स्याद् दृष्ट्वैव रामं व्यसने निमग्नम् अहं पुनर्देवकुमाररूपमलङ्कृतं तं सूतमाव्रजन्तं नन्दामि पश्यन्नपि दर्शनेन भवामि दृष्ट्वैव पुनर्युवेव विनापि सूर्येण भवेत् प्रवृत्तिवर्षता वज्रधरेण वापि रामं तु गच्छन्तमितः समीक्ष्य जीवेन कश्चित्विति चेतना मे विनाशकामा महिताममित्रा ममाशयं मृत्युमिवात्मनस्त्वां चिरं बताङ्केन घृतासि सर्पि महाविषातेन हतोऽस्मि मोहात् मया च रामेण च लक्ष्मणेन प्रशास्तु हीनो भरतस्त्वया सह पुरञ्च राष्ट्रञ्च महीं सपर्वतां ममाहितानां च भवाभिहर्षिणी नृशंसवृत्ते व्यसनप्रहारिणि प्रसह्यवाक्यं यदि हाद्यभाषसे ननामते केन मुखात् पतत्यथो विशीर्यमाणा दशनाः सहस्रधा न किञ्चिदाह हितमप्रियं वचो न वेत्ति रामः परुषाणि भाषितुं
कथं नु रामे ह्यभिरामवादिनी ब्रवीषि दोषान् गुणनित्यसम्मते प्रताम्य वा प्रज्वल वा प्रणस्य वा सहस्रशो वा स्फुटिता महीं व्रज न ते करिष्यामि वचः सुदारुणं ममाहितं केकयराजपांसनि क्षुरोपमां नित्यमसत्प्रियं वदां प्रदुष्टभावां स्वकुलोपघातिनीं न जीवितुं त्वां विषहे मनोरमां दिधक्षमाणां हृदयं सबन्धनं न जीवितं मेऽस्ति कुतः पुनः सखं विनात्मजेनात्मवतः कुतो रतिः ममाहितं देवि न कर्तुमर्हसि सुश्रामि पादावपि ते प्रसीद मे स भूमिपालो विलपन्ननाथवत् स्त्रिया गृहीतो हृदयेति मात्रया पपात देव्याश्चरणो प्रसारिता उभाव संस्पृश्य यथा तुरस्तथा इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे कैकेयी निर्वर्तनप्रयासो नाम 12 सर्गः। जानकीकान्तस्मरणं जय जय राम राम।